अध्याय पञ्चदशः श्रीपुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधशाखा अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्रुधर्व प्रसुतात् शाखा गुणप्रवृद्धा विषयप्रवाला अधस्वमूलान्यनुसन्ततानि कर्मानुबन्धि निमनोष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च संप्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशास्त्रेण दृढेन छित्त्वा। पदं तत् परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय। त्वमेव चाद्यं पुरुषं प्रपद्ये यत प्रवृत्ति प्रसुता पुराणी। निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः द्वन्द्वैर्विमुक्तः सुखदुःखसंज्ञैर्गच्छन्त्यमूढा पदमव्ययं तत्। न तद्भास्यते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तदामं परमं मम। ममेवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतेश्वरः गृहीत्वैतानि संयाति वायुगन्धानि वासयात्। श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। उद्ग्रामन्तं स्थितं वापि उज्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः। यदा आदित्यगतं तेजो जगद्भाष्यते अखिलं यच्चन्द्रमसि यच्चाग्नो ततेजो विद्धिमामकम्। गामावेश्य च भूतानि धारयामहमोजसा पाश्नामि चौषधिः सर्वः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणेन देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। सर्वस्य चाहं यदि सन्निविष्टो मतः स्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वैद्यो वेदान्तकृद्वेदविदेव चाहम्।
द्वाविमो पुरुषो लोके क्षर अक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थो अक्षर उच्यते उत्तमपुरुषस्त्वन्यः परमात्मेत्युदायतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वर यस्मात् क्षरमतीतोऽहम् क्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्मूढो जानाति पुरुषोत्तमः सः सर्वविद् भजति मां सर्वभावेन भारतः इति गुह्यतमं शास्त्रमिदं मुक्तं मया नद्य एतद्बुद्ध्वा बुद्धिमान् स्यात्कृत्कृत्य स्वभारत स्यात्कृत्कृत्यश्च भारतः इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम 15 सम्पूर्णम्।